येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। ईपीजी पाठशालायां भवतां समेषां व्याकरणम् अधिजिगांसमानानां स्वागतं करोमि। अद्य अहं पाणिनिना रचितायाः अष्टाध्याय्याः प्रथमाध्यायस्य तृतीयपादः चतुर्थपादः इति पादद्वयम् आश्रित्य तद्गतान् विषयान् विवरीतुम् ईहे। एतदर्थम् इदमस्माभिः चिन्तनीयं यत् पाणिनेः इयम् अष्टाध्यायी संगतिविशेषेण क्रमविशेषेण सम्पृक्ता वर्तते। अतः न कोऽपि विषयः साक्षात् उपस्थापितः, सम्यक् पौर्वापर्यं विषयगतं यत् क्रमिकम् उपस्थापनं तत्सर्वं समालोच्य अत्र उपनिबद्धः वर्तते। एतत् सर्वं विचार्य अत्र केचन विषयाः समुन्नीयन्ते। प्रथमं तावत् यथा धातुरूपाणां विवेचनं क्रियते, धातुस्वरूपं किम् इत्यस्य विषये भगवान् पाणिनिः पूर्वं धातुसंज्ञां करोति। भूवादयो धातवः, तथा भूवादयो धातवः इति सूत्रम् उच्चार्य पुनः धातुगतान् इत्संज्ञकवर्णान् उपादाय कथं तेषाम् इत्संज्ञकवर्णानाम् इत्संज्ञा भवतु एतदर्थम् इत्संज्ञाविधायकसूत्राणि उपस्थापितवान्। अनन्तरम् इत्संज्ञायां जातायां पुनः इत्संज्ञाधारेण आत्मनेपदविधानं परस्मैपदविधानं च तेन कृतम्। अतः मद्दृष्ट्या एवं विचारः क्रियते। सर्वप्रथमं तृतीयपादे चतुर्थपादे च यावन्ति संज्ञासूत्राणि सन्ति तेषां समेषामेव संज्ञासूत्राणां यथाक्रमम् अस्माभिः विचारः क्रियते। प्रथमं संज्ञासूत्रं भवति धातुसंज्ञासूत्रं। तत्र मूलं सूत्रं भूवादयो धातवः। वस्तुतः धातु पदम् ईश्वरवाचकमपि उपनिषदि दृश्यते। धातुप्रसादान् महिमानमात्मनः दधाति सर्वं पुष्णाति धारयति सर्वं स धातुः ईश्वरः। अथापि दधाति विविधान् अर्थान् स धातुः इति दृष्ट्या धातोः मुख्यवाचकता वैयाकरणेः स्वीक्रियते। इदानीं धातुसंज्ञा व्याकरणशास्त्रे क्रियते, तदर्थं सूत्रं विद्यते भूवादयो धातवः। सूत्रस्य एवं भूतः विग्रहः वर्तते भूश्च वाश्च इति भूवौ, आदिश्च आदिश्च इति आदि। तो भूवौ आदि येषां ते भूवादयः। प्रथम आदिशब्दः व्यवस्थावाची, द्वितीयश्च आदिशब्दः प्रकारवाची। एवं भूप्रभृतयः वासदृशाः ये भवन्ति ते धातवः भवन्ति। एवं क्रियावाचिनः भुवादयो धातुसंज्ञा भवन्ति इति निश्चीयते। धातुसंज्ञायां जातायां धातुगतानां संज्ञात्वेन अपेक्षितवर्णानाम् इत्संज्ञा यथा स्यात् एतदर्थम् इत्संज्ञाविधानं कृतं सूत्रकारेण। एतदर्थं मन्ये सप्तसूत्राणि अत्र समाकलितानि। तत्र सर्वप्रथमं सूत्रं विद्यते उपदेशे जनुनासिक इत्। उपदेशावस्थायां यः अनुनासिकः अच् वर्तते तस्य इत्संज्ञा भवति। एवमेव पुनः हलन्त्यमिति सूत्रेण पूर्वसूत्रेण अचः इत्संज्ञा कृता, उत्तरसूत्रेण उपदेशावस्थायां विद्यमानस्य हलः इत्संज्ञा क्रियते, येन जस् इत्यत्र सकारस्य इत्संज्ञा प्राप्यते। पुनः एकेन निषेधकसूत्रेण इत्संज्ञायाः निषेधोऽपि क्रियते। न विभक्तौ तु स्माः सूत्रेण तेन विभक्तिस्थस्य तवर्गस्य मकारस्य सकारस्य च इत्संज्ञा अनेन वार्यते। पुनः इत्संज्ञाक्रमे बहूनि सूत्राणि उपन्यस्तानि, यथा आदिर्यटुडवः एषः प्रत्ययस्य आदिर्यटुडवः लशक्वतधिते। एवं भूतानि सप्तसूत्राणि अत्र आकलितानि, यानि सूत्राणि इत्संज्ञया सम्बद्धानि सन्ति। इत्संज्ञायाः पुनः फलं किम् इति जिज्ञासायां सूत्रकारः स्वयमेव एकं सूत्रम् उपन्यस्यति। तच्च सूत्रं तस्य लोपः, इत्संज्ञायाः फलं लोपः।
यस्य संज्ञा भवति तस्य च लोपः सम्पद्यते। एवं चतुर्थे पादे पुनः संज्ञानाम् उपन्यासः वर्तते। तत्र प्रथमा संज्ञा भवति नदी संज्ञा। यूस्त्र्याख्यौ नदी, दीर्घ उकारान्तस्य नित्यस्त्रीलिङ्गिशब्दस्य नदी संज्ञा क्रियते। वस्तुतः इयं संज्ञा अन्वर्थसंज्ञा नास्ति, अपि तु कृत्रिमा संज्ञा विद्यते। अतः अत्र नदीसंज्ञाक्रमे एकेन नदीसंज्ञा क्रियते, पुनः नेयङ्गुभङ्गस्थानावस्थिसूत्रेण नदीसंज्ञायाः निषेधोऽपि क्रियते। वामी इति सूत्रेण आमी विकल्पेन नदीसंज्ञा क्रियते। पुनः नीतिहरश्च इति वाक्यद्वयात्मकस्य सूत्रस्य अपि अत्र व्यवस्थापनं विद्यते। इति तावता चतुर्भिः सूत्रैः नदीसंज्ञायाः सम्यक् विवेचनम् अध्याय्याः चतुर्थे पादे च दृश्यते। एतदनन्तरम् अत्रैव क्रमे घीसंज्ञायाः उपस्थानं वर्तते। शेषो घ्यसखी इत्यनेन तर्हि सखीशब्दवर्जं हर्षुकारान्तस्य घीसंज्ञा क्रियते। घीसंज्ञायाः फलम् अच्छघेः घेर्ङिति इत्यादि सूत्राणां प्रवृत्तिः वर्तते। तेन हरेः हरिणा इत्यादि रूपाणां तत्र सिद्धिः जायते। एवमेव अत्रैव क्रमेण घीसंज्ञायां पतिः समास एव इति नियमाकारम् एकं सूत्रं दृश्यते। यदि पतिशब्दस्य घीसंज्ञा भवति तर्हि समासस्य भवति। तेन नृपतिना भूपतिना इत्यत्र घीसंज्ञा जायते। केवलं यत्र पतिशब्दः वर्तते तस्य घीसंज्ञा न भवति। तेन तृतीयैकवचने पत्या इति जायते, न तु भूपतिना इतिवत्। एवमेव पुनः अत्रैव षष्ठीयुक्तच्छन्दसि वा एकं छान्दसं सूत्रं विद्यते। छान्दसं सूत्रं विद्यते। तत्र वेदे तु तथा भवति, लोकेपि क्वचित् दृश्यते। यथा सीतायाः पतये नमः, परन्तु लोके यः प्रयोगः दृश्यते सः नितराम् आर्षः लौकिको वा असाधुर् वा इति शक्यते स प्रयोगः वक्तुम्। एवम् अत्रैव क्रमे पुनः लघुसंज्ञा, दीर्घसंज्ञा, लघुसंज्ञा, गुरुसंज्ञा उपादीयते। ह्रस्वस्य लघुसंज्ञा भवति। संयोगे परे पुनः लघुवर्णस्यैव गुरुत्वं जायते, ह्रस्वस्यैव गुरुत्वं जायते इत्येतत् प्रकारेण व्यवस्थापनम् अत्र दृश्यते। एवमेव अङ्गसंज्ञा, यस्मात् प्रत्ययविधिस्तदादि प्रत्ययङ्गमिति सूत्रेण प्रकृतिभागस्य क्वचित् तदेकदेशस्य अङ्गसंज्ञा क्रियते। यस्मात् यो प्रत्ययो विधीयते तस्मिन् प्रत्यये परे तदादिशब्दस्वरूपस्य अङ्गसंज्ञा भवति। तेन अङ्गाधिकारे विहितं यत् कार्यं तत् कार्यं तस्य जायते। एवम् अङ्गसंज्ञानन्तरं पाणिनिव्याकरणे पदसंज्ञायाः व्यवस्थापनं विद्यते। अत्र चत्वारि सूत्राणि पाणिनिव्याकरणे पठितानि। यथा सुप्तिङन्तं पदम् इति प्रमुखम् आदिमं सूत्रं, पुनः तदनन्तरं सूत्रं विद्यते नक्ये, एतदनन्तरं सिति च अन्तिमं सूत्रं विद्यते स्वादिष्वसर्वनामस्थाने। सिति च इति सूत्रेण इव स्वतः नक्ये इति सूत्रेण नान्तस्य क्यचि क्यङि परे पदत्वं जायते। तेन राजीयति इत्यत्र नकारस्य लोपो भवति। एवं क्रमेण राजीयति इति रूपं निष्पद्यते। किञ्च सिति च इत्यनेन भवतष्ठक्षसौ इति छस् प्रत्ययः, तस्य सित्वात् पदत्वं जायते। तेन भवदीयः इत्यत्र भवत् ईय इत्यवस्थायां छस्य ईयादेशे पुनः तत्र जस्त्वेन भवदीयः दकारश्रवणं भवति। ठकि तत् नास्ति, यथा तेन भावत्कः इत्यत्र जस्त्वं न भवति, परन्तु छसि भवदीयः इत्यत्र जस्त्वं जायते। एवमेव स्वादिष्वसर्वनामस्थानम् इति सूत्रमपि पदसंज्ञाविधायकं। पदसंज्ञाविधानानन्तरं यचि भम् इति सूत्रम् उपक्रम्य भसंज्ञायाः आरम्भः कृतः। वस्तुतः चतुर्थपादे संज्ञायाः परस्परं बाध्यबाधकभावो दृश्यते। आकडारादेका संज्ञा इति सूत्रं विद्यते। कडाराः कर्मधारयः इत्यतः प्राक् एकस्य एकैव संज्ञा इति नियमाकारतया इदं सूत्रं भासंज्ञायां सत्यां पदसंज्ञायाः बाधो भवति इति तावता भासंज्ञा अत्र उपन्यस्यते। भासंज्ञा विषयेपि पदत्रयं सूत्रत्रयम् अत्र दृश्यते। यचिभं तसौ मत्वर्थे अयस्म्यादीनि छन्दसि। अयस्म्यादीनि छन्दसि इति छान्दसं सूत्रं। किञ्च तसौ मत्वर्थे इति सूत्रेण यदि भसंज्ञा भवति तेन विद्युत्वान् इत्यत्र जस्त्वं न जायते। किञ्च सरस्वती इत्यत्रापि सान्तत्वात् मतु प्रत्यये परे अत्र भसंज्ञा भवति। तेन
पदत्वस्य बाधात् उत्वं न भवति, तेन सरोवति इति अनिष्टं रूपं न सम्पद्यते। अतः पदत्रये सूत्रत्रयेन अत्र भासंज्ञायाः अपि विधानं दृश्यते। एतदनन्तरम् अत्रैव क्रमे आत्मनेपद परस्मैपद संज्ञा अपि क्रियते। लपरस्मैपदं तङ्गानावात्मनेपदम् अन्ते चतुर्थपादस्य अवसाने संज्ञाद्वयं पुनः विधाय अयं च पादः अध्यायश्च समाप्तिम् आनीतः। तद्यथा परसन्निकर्षः संहिता। वर्णानां यः अतिशयितः सन्निधिः वर्तते सः सन्निधिरेव संहितापदेनोच्यते। अत्यन्तसन्निधिः इत्यस्य इदं तात्पर्यं यत् अर्धमात्राकालिकोच्चारणात् अधिकः यदि व्यवायः वर्तते वर्णयोः तदानीं तत्र संहिता न भवति। यदि संहिता अभीष्टा चेत् तर्हि वर्णानाम् अतिशयितः सन्निधिः अपेक्ष्यते। एवं अवसानसंज्ञा अपि यत्र दृश्यते। यथा विरामोऽवसानम् इति सूत्रमेकं वर्णानाम् अभावः अवसानसंज्ञो भवति। वर्णानाम् अभावः नाम वर्णस्य अभावः नाम वर्णोच्चारणाभावः। क्वचित् अभावस्यापि पौर्वापोर्यरूपेण अवस्थानं कल्पितं भवति। यथा खर्वसानोर्विसर्जनीयः इति वस्तुतः वर्णानाम् अभावः वर्तते, अभावस्यापि पूर्वापरिभावः तत्र आरोप्यते, तेन खर्वसानोर्विसर्जनीयः इत्यत्र अवसाने परे अभिष्टं कार्यं सम्पद्यते। इत्थम् अस्माभिः यदि दृश्यते यत् बहुविधाः संज्ञाः प्रथमाध्यायस्य तृतीये चतुर्थे पादे च उपन्यस्ताः सूत्रकारेण। पुनः अत्रैव भागे काशाञ्चन परिभाषाणाम् उपन्यासो दृश्यते। तद्यथा एकं परिभाषासूत्रं विद्यते यथा संख्यमनुदेशः समानां। वस्तुतः समसंबन्धी विधिर् यथा संख्यं स्यात् इति दीक्षितेन वृत्तिः तत्र लिखिता। किञ्च अपरा भवति स्वरितेनाधिकारः। किञ्च तृतीया परिभाषा विप्रतिषेधे परं कार्यं। स्वरितेनाधिकारः इति सूत्रेण स्वरितत्वशब्दयुक्तम् अधिकृतं बोध्यं। पाणिनीव्याकरणे यत्र स्वरितचिह्नं भवति तस्य पदस्य अनुवृत्तिः भवति। वस्तुतः अनुवृत्तेः निवृत्तिरपि अनेनैव स्वरेण भवति। यथा च अस्माभिः सूत्रं विच्छिद्य पाठः क्रियते स्वरिते नाधिकारः, तदानीम् अधिकारस्य निवृत्तिरपि अनेनैव सूत्रेण बोध्यते। किञ्च क्वचित् एकदेशस्य, क्वचित् सम्पूर्णस्य पदस्य, क्वचित् सम्पूर्णस्य सूत्रस्य अनुवृत्तिः या दृश्यते तत्रापि स्वरितत्वप्रतिज्ञायाः इव माहात्म्यम् अवगन्तव्यम्। यथा अवसरं तत्सर्वम् अनुवर्तते। क्वचित् सूत्रं, क्वचित् पदमात्रं, क्वचित् च पदैकदेशमात्रम् अनुवर्तते। यथा लक्ष्यं सर्वत्र व्याख्यानं भवति। किञ्च विप्रतिषेधे परं कार्यम् इत्येकं सूत्रं। विप्रतिषेधो नाम तुल्यबलविरोधः। हेतोः तादृशे विरोधे परं कार्यं न भवति, अपि तु यत्र तुल्यबलविरोधः एकस्मिन् लक्ष्ये शास्त्रद्वयं प्रवर्तते, परं तत्र किं शास्त्रं तत्र प्रवर्तनीयं, किञ्च शास्त्रम् उपेक्षणीयम् इति संशये प्राप्ते इदं सूत्रमायाति। प्रतिषेधे परं कार्यं। परं नाम अष्टाध्यायिक्रमे यत् सूत्रं परं भवति तत् सूत्रस्य यः विधिः स विधिः तत्र अनुष्ठीयते, अनुपाल्यते। एवम् एकं सूत्रम् अत्र विचाराय नीयते यथा संख्यमनुदेशः समानाम्। तच्च सूत्रं यथा संख्यमनुदेशः समानाम्। तत्र सूत्रे संख्यापदं यद्वर्तते, संख्या नाम क्रमेण ज्ञानं, संख्याम् अनतिक्रम्य यद्भवति तत् यथासंख्यं भवति। अनुदेशः नाम पदज्ञानानन्तरं जायमानः वाक्यार्थबोधकालिकः यः सम्बन्धः स अनुदेशः। इत्थं समसंख्यानां येन क्रमेण पदज्ञानं भवति तेनैव क्रमेण वाक्यार्थबोधविषयीभूतः सम्बन्धोऽपि ज्ञातव्यः इति सूत्रार्थः फलति। यथा नन्दिग्रहीपचादिभ्यो ल्युनिन्यचः इति सूत्रम्। एतेन सूत्रेण नन्द्यादिभ्यो ल्युः, ग्रह्यादिभ्यः णिनिः, पचादिभ्यो अच् इति यथासंख्यं भवति। तत्र शत्रुं मित्रं विपत्तिं च जय रञ्जय भञ्जय इति यथाक्रमम् अन्वयो भवति, लोके दृश्यते, तथैव अत्रापि भवति। अत्रापि भूयान् विचारः तत्र शास्त्रेषु विवेचनप्रसङ्गे कृतो वर्तते। एवम् अत्र विप्रतिषेधे परं कार्यं, किञ्च स्वरितेनाधिकारः, यथासंख्यमनुदेशः समानाम् इति सूत्रत्रयं परिभाषात्वेन अस्माभिः गृहीतुं शक्यते। अतः परम् अधिकारसूत्राणां विचारः क्रियते यत् उत्तरोत्तरगमनं रूपः अधिकारो भवति, किञ्च योगे उपतिष्ठते
इति वाक्येन भाष्यकारेण यत् अधिकारस्वरूपं वर्णितं तदाधारेण अत्र अधिकारसूत्राणि बहुविधानि दृष्टानि। आकडारादेका संज्ञा इति अधिकारसूत्रमेव मन्तव्यं। वस्तुतः अनेन सूत्रेण कडाराः कर्मधारय इत्यतः प्राक् एकस्य एकैव संज्ञा भवति, सा संज्ञा परा अनवकाशा च भवति। वस्तुतः अनेन सूत्रेण नियमनं क्रियते यत् एकैव संज्ञा भवतु, द्वे संज्ञे अनवा बह्व्यः संज्ञाः इति रीत्या नियमनं क्रियते। यत्र च संज्ञाद्वयस्य समावेशः इष्यते तत्र तु चकारादियोगः पदान्तरयोगेन आयासान्तरेण च पुनः तादृशरूपस्य तादृशकार्यस्य सिद्धिर्भवति। पुनः अत्रैव द्वयोः पादयोः एकम् अधिकारसूत्रं भवति कारके। अत्र सप्तम्यन्तं पदं दृश्यते, परन्तु व्याख्याकृद्भिः यत्र प्रथमार्थे सप्तमी इत्युक्त्वा व्याख्यातं। कारके इति सूत्रं 33 सूत्राणि व्याप्नोति। एतैः सूत्रैः विभिन्नानि कारकानि यथम् उपस्थापितानि। तत्र कश्चित् क्रमो दृश्यते। यथा कारकप्रकरणे सर्वप्रथमम् अपादानकारकम् उपन्यस्तं, तदनु सम्प्रदानकारकम् उपन्यस्तं, पुनः करणकारकम्, अधिकरणकारकं, कर्मकारकम्, अन्ते च कर्तृकारकं द्वाभ्यां सूत्राभ्याम् अत्र न्यस्तं। वस्तुतः कारकाणि षडेव भवन्ति इति कृत्वा षण्णामेव अत्र समावेशो वर्तते। यथा च प्रथितमेकं पद्यं कर्ता कर्म च करणं च सम्प्रदानं तथैव च अपादानाधिकरणं च इत्याहुः कारकाणि षट् इति। अत्रैव भागे प्राग्रीश्वरान्निपाताः इति सूत्रेण निपातस्यापि अधिकारः दृश्यते। निपाताः इत्यतः आरभ्य प्राग्रीश्वरान्निपाताः इति सूत्रात् आरभ्य विभाषा क्री इति सूत्रं यावत् 43 सूत्राणि भवन्ति। यैः सूत्रैः निपातसंज्ञा तत्तत्पदानां क्रियते। अत्रैव मध्ये 20 सूत्राणि भवन्ति, यैः सूत्रैः गतिसंज्ञा विधीयते। पुनः गतिश्च उर्यादिच्चिडाश्च अनुकरणं च नितिपरम् इत्यादिभिः सूत्रैः 20 सूत्राणां गतिसंज्ञा विधीयते। किञ्च तदनन्तरं 16 संख्याकैः सूत्रैः कर्मप्रवचनीयाः इत्यधिकारे कर्मप्रवचनीयविधायकानि सूत्राणि उपन्यस्तानि। तत्र दृश्यते अनुर्लक्षणे हीने च उपोदिके च आङ्मर्यादावचने इत्यादि क्रमेण कर्मप्रवचनीयसंज्ञानाम् उपन्यासो वर्तते। कर्मप्रवचनीयसंज्ञायाः इदं फलं यत् गत्युपसर्गसंज्ञायाः बाधो यथा स्यात्। यथा यस्मिन् पक्षे कर्मप्रवचनीयसंज्ञा भवति तस्मिन् पक्षे गतिसंज्ञायाः उपसर्गसंज्ञायाश्च बाधो जायते। यथा अपिस्तुयात् इत्यत्र षत्वं प्राप्यते उपसर्गात् सुनोति इत्यादिना, परन्तु कर्मप्रवचनीयसंज्ञा जायते अतो हेतोः तेन सूत्रेण विधीयमानं यश्षत्वं तद् अत्र न भवति। एवमेव गतिसंज्ञायाः बाधनेन उपसर्गसंज्ञायाश्च बाधनेन षत्वं निवार्यते। गतिसंज्ञायाः बाधनेन च तत्रैव गतिर्गतौ इति निघातः स्यापि यथा इत्थं वारणं भवति। एवं दृश्यते यत् 16 संख्याकैः सूत्रैः अत्र कर्मप्रवचनीयसंज्ञानाम् संज्ञायाः अनुशासनं विद्यते। तद्यथा अधीः बहूनि सूत्राणि यत्र वर्तन्ते। लक्षणेत्थं भूताख्यान भागविप्सासु प्रतिपर्यनवः अधिपरि अनर्थकौ आङ्मर्यादावचने सुःपूजायाम् अतिरतिक्रमणे च। एवं बहुभिः सूत्रैः अत्र कर्मप्रवचनीयसंज्ञा क्रियते। अन्तिमं सूत्रं वर्तते अधीरीश्वरे विभाषा क्री। वस्तुतः तद्व्याप्य भवति। अधीरीश्वरे इति सूत्रम् अभिव्याप्य कर्मप्रवचनीयसंज्ञा क्रियते। अतः अधि इत्यस्य अनुवृत्तिः विभाषा क्री इति सूत्रे भी भवति। अतो हेतोः उभाभ्यां सूत्राभ्यां कर्मप्रवचनीयसंज्ञा क्रियते। कर्मप्रवचनीयसंज्ञायाः फलं किं? प्रथमं फलं तु गतिसंज्ञायाः उपसर्गसंज्ञायाः बाधः। द्वितीयं फलं विभक्तिविधानं। यथा कर्मप्रवचनीयुक्ते द्वितीया इति द्वितीया विधानं भवति। किञ्च प्रतिनिधिप्रतिदाने च यस्माद् इति सूत्रेण पञ्चमी विधानं। किञ्च यस्मादधिकं यस्य चेश्वरवचनं तत्र सप्तमी इति सप्तमी विभक्तेः विधानम्। एवं कर्मप्रवचनीयोगे विभक्तित्रयं विधीयते। द्वितीया विभक्तिः, पञ्चमी विभक्तिः, किञ्च सप्तमी विभक्तिः। एवम् एतदनन्तरम् अस्माभिः वस्तुतः ये अर्थाः अत्र कर्मप्रवचनीयसंज्ञायाम् उक्ताः ते अर्थाः सर्वेपि द्योत्याः अर्थाः। यदि द्योत्याः अर्थाः न स्वीक्रियन्ते तदानीं व्याकरणानां या प्रतिज्ञा वर्तते निपातानां द्योतकत्वं सा प्रतिज्ञा हीयते। अतो हेतुः द्योतकत्वमेव अस्माभिः अङ्गीक्रियते। एतेषु अर्थेषु द्योत्येषु एवम् उपादीनां कर्मप्रवचनीयसंज्ञा भवति
इति फलितं भवति। एतदनन्तरम् अस्माभिः इदं विवरितुं शक्यते यत् अत्रैव भागे आत्मनेपदविधायकसूत्राणाम् उपन्यासः वर्तते। वस्तुतः आत्मनेपदविधानं यत् सूत्रकारेण कृतं तत्र अनेकविधा व्यवस्था वर्तते, अनेकविधा च पद्धतिः सूत्रकारेण अङ्गीकृता। प्रथमा पद्धतिः यत् अनुबन्धमूलकं व्यवस्थापनं तद्यथा अनुदात्तङित आत्मनेपदं, यत्र अनुदात्तेतः धातवः भवन्ति, ङितश्च धातवः भवन्ति, एवं भूतेभ्यः धातुभ्यः आत्मनेपदं भवति। अत्र अनुबन्धम् आश्रित्य धातुगतम् अनुबन्धं चाश्रित्य आत्मनेपदविधानं दृश्यते। किञ्च एतदनन्तरं भावकर्मणोः आत्मनेपदविधानं भवति। भावे लकारः किञ्च कर्मणि यः लकारः स च आत्मनेपदतः एवं लकारे आत्मनेपदं विधीयते। तेन अभावी बभूवे इत्यत्र आत्मनेपदं दृश्यते। किञ्च कर्मणि यथा मया अगामि, मया अपाठि, मया अदर्शि इत्यादीनि रूपाणि दृश्यन्ते। हस्यते, शय्यते इत्यादि रूपाणि यानि तद्भावकर्मणोः इति सूत्रेण आत्मनेपदविधानेन सम्पद्यन्ते। कर्तरि कर्म व्यतिहारे इत्यपि एकं सूत्रं। तर्हि कर्तरि अत्र यः लकारः तत्र आत्मनेपदं तद्यथा व्यतिलूनिते। कर्मव्यतिहारः अत्र अन्यस्य योग्यं कार्यं यदि कश्चित् अन्यः करोति तत्र कर्मपदं क्रियापदम् अतो हेतोः कर्मव्यतिहारः नाम अन्यस्य योग्यं कार्यं यदि अन्यः करोति चेत् कर्मव्यतिहारः सञ्जातः इति तावता तादृशे द्योत्ये अत्र कर्तरि आत्मनेपदं भवति। तथा व्यतिलूनिते इत्यादि रूपं व्यतिलूनिते इत्यत्र आत्मनेपदं फलति। एवम् अस्माभिः दृश्यते यत् उपसर्ग निबन्धनापि काचित् व्यवस्था आत्मनेपदे दृश्यते। तद्यथा विपराभ्यां जेः विपरा पूर्वका जी धातोः आत्मनेपदं भवति। यत्र जी धातोः एवं साक्षात् धातोः परस्मैपदं जायते, जयति इत्येव भवति। परन्तु विपूर्वकात् जी धातोः परापूर्वकात् जी धातोः आत्मनेपदविधानात् विजयते, पराजयते इति रूपं सिद्धं भवति। एवं धात्वर्थात् यदि प्रतीयमानः अन्यः अर्थो भवति तेषु अर्थविशेषेषु आत्मनेपदविधानं दृश्य गन्धरावक्षणसेवनसासिक्य प्रतियत्नप्रकथनोपयोगेषु क्रियाः इत्यनेन सूत्रेण अर्थविशेषे धातुविशेषात् आत्मनेपदं विधीयते। एवमेव अस्माभिः दृश्यते यत् अकर्मक सकर्मक व्यवस्थापनेनापि अकर्मकात् धातोः सकर्मकात् धातोः आत्मनेपद परस्मैपद प्रत्ययविधानं दृश्यते। तथा कर्मकात् इत्यधिकारे आत्मनेपदविधानं दृश्यते। परन्तु तदधिकारे गम धातोः किञ्च हन् धातोः नित्यसकर्मकस्य धातोः उपादानं वर्तते। तत्र कथं सकर्मकस्य धातोः पुनः अकर्मकत्वं स्यात् इति शङ्का निवारणाय तत्र एका कारिका प्रथते। धातोः अर्थान्तरे वृत्तेः धात्वर्थेनोपसङ्ग्रहात् प्रसिद्धेरविवक्षातः कर्मणो कर्मिका क्रिया। पुनः विभक्त्या श्रुतापि काचित् व्यवस्था आत्मनेपदविधाने वर्तते। तथा समस्तृतीया युक्तात् अर्थेन सञ्चरते। तृतीयायुक्तत्वात् अत्र आत्मनेपदविधानं वर्तते। किञ्च दानस्य सात् चेत् चतुर्थ्यर्थे या तृतीया तादृशतृतीया योगे दानधातोः प्रयोगे आत्मनेपदं भवति। अतः दास्या संयच्छते कामुकः यत् आत्मनेपदं वर्तते तत् एतत् अनुबन्ध्यात्मनेपदं वर्तते। किञ्च प्रत्ययान्तता मूलिका अपि आत्मनेपदव्यवस्था वर्तते। यथा पूर्वत् सनः ज्ञाश्रूष्मदृशां सनः इति सन्नन्तात् धातोः आत्मनेपदं विधीयते। जिज्ञासते, शुश्रूषते इत्यादि रूपाणि तत्र सम्पद्यन्ते। यथा एधते इत्यत्र धातोः आत्मनेपदं सुतरां तस्मात् धातोः यदि सन् प्रत्ययः क्रियते चेत् तर्हि सन्नन्तस्यापि तस्य धातोः आत्मनेपदत्वं यथा एदिधिषते इति रूपं सम्पद्यते। एधते इत्यत्र आत्मनेपदं सनि च कृते ततो धातोः आत्मनेपदम् एदिधिषते तदर्थं सूत्रं विद्यते पूर्वत् सनः। एवम् अस्माभिः विचारः क्रियते। लकाराश्रितव्यवस्थापि दृश्यते। तथा लुटि च क्लृपः म्रेते लुङि लुङोश्च इत्येवम् अस्माभिः अनुभूयते यत् आत्मनेपदविधाने सूत्रकारेण बहुविधा शरणिः समाश्रिता। स्वरितकितः कर्तृभिप्राये क्रियाफले इत्येकं सूत्रं विद्यते। तर्हि कर्तृभिप्राये क्रियाफले कर्तारम् अभिप्रैति इति कर्तृभिप्रायः। कर्तृभिप्रायं यदि क्रियाफलं भवति, यदि क्रियायाः फलं कर्तारम् अभिप्रैति तदानीम्
आत्मनेपदं। यदा च व्यापारजन्यं यत् फलं क्रियायाः यत् फलं तत् फलं यदि कर्तृभिन्नगामी भवति तदानीं परस्मैपदं भवति। वस्तुतः आत्मनेपदं परस्मैपदम् इति संज्ञा स्वीकारे इयमेव दृष्टिः पाणिनेः मन्यते। यतः आत्मनेपदस्य विधानं पूर्वं कृतं, परस्मैपदविधानं च अनन्तरं कृतं। यतोहि आत्मनः प्रथमोपस्थितिः भवति, परस्य च तदपेक्षया अनन्तरम् उपस्थितिः भवति। अयमपि एकः हेतुः भवितुमर्हति। अतो हेतोः व्यापकत्वात् आत्मनेपदस्य पूर्वम् उपस्थापनं, परस्मैपदविधायकशास्त्रस्य अनन्तरम् उपस्थापनम् अस्माभिः दृश्यते। परस्मैपदविधाने शेषात् कर्तरि परस्मैपदम् इति सूत्रम् उपन्यस्तं पूर्वम्। अनन्तरम् अत्रैव क्रमे इतः आरभ्य लुटि च कृपः इति सूत्रं यावत् षोडशसङ्ख्याकैः सूत्रैः परस्मैपदव्यवस्थापनं सूत्रकारेण कृतम्। अनुपराभ्यां क्रियः अनुपरा इत्युपसर्गाभ्याम् अनन्तरं यदि क्री धातुः भवति, डुक्रिङ्करणे इति रूपः धातुः भवति, ततः परस्मैपदं जायते। अनुकरोति पराकरोति रूपं सम्पद्यते। अभिप्रत्यतिभ्यः क्षिपः एभ्यः उपसर्गेभ्यः क्षिप धातुः परस्मैपदं भवति। अभिक्षिपति इत्येवं रूपं सम्पद्यते। एवं प्राद्वः प्रोपसर्गात् वः धातुः परस्मैपदं भवति। अतः प्रवहमाणः इत्येवं रूपं यद् तथाविधैः मनीषिभिरपि उच्चार्यते तत् शास्त्रं विस्मृत्यैव उच्चार्यते। प्रवहति षोडशसङ्ख्याकैः सूत्रैः अत्र परस्मैपदविधानमपि दृश्यते। अनन्तरम् अत्रैव क्रमे अस्माभिः दृश्यते यत् कारके इति अधिकृत्य कर्तृकर्मादिकारकाणां संज्ञाद्वारा व्यवस्थापनं सूत्रकारेण कृतं। कारकव्यवस्थापनाय भूयान् दृष्टिसमुन्मेषः सूत्रकारस्य दृश्यते। कारके इत्यतः आरभ्य किञ्च 33 संख्याकैः सूत्रैः यथाक्रमं कारकानि व्यवस्थापितानि। तत्र इदम् अस्माभिः नूनं चिन्तनीयं यत् कारकं किं भवति। आदौ कारकं विमर्शनीयं। क्रियाजनकं कारकं भवति। भाष्यकारेण उक्तं क्रियां निर्वर्तयति सम्पादयति तत् कारकं भवति। तर्हि क्रियाजनकं कारकं, जनकम् अत्र कारणरूपं, कारणं च भवति अन्यथा सिद्धिशून्यत्वे सति नियता पूर्ववर्तिता कारणत्वं भवेत्। तस्य क्रियायाः जनने यस्य कारणता तत् कारणं भवति। क्रियाजनकं कारकम् इति संक्षेपः। तत्र कारकानां विन्यासे सूत्रकारस्य काचित् दृश्यते। प्रथमम् अपादानकारकम् उपादीयते, ध्रुवमुपाये अपादानम्, अनन्तरं च उपादीयते सम्प्रदानकारकम्, अनन्तरं च करणकारकं, पुनः अधिकरणकारकं, पुनश्च कर्मकारकम्, अन्ते च कर्तृकारकं। वस्तुतः एतेषाम् एवं भूते क्रमे किं बीजं तत्र बाध्यबाधकभावः यथा स्यात् एतदर्थम् अत्र एवं भूता शरणे स्वीकारे अयं हेतुः भवितुम् अर्हति। तद् यथा अपादानम् उत्तराणि कारकानि बाधन्ते। अतो हेतोः धनुषा विद्यते इत्यत्र धनुषः यदा तथात्वेन साधक्तमत्वेन ग्रहणं भवति, यद्यपि धनुषः वाणदृष्ट्या धनुषः अवधित्वं वर्तते, तथापि अत्र अपादानस्य बाधनात् किञ्च करणत्वविवक्षायाम् अत्र धनुषा विद्यते इत्यत्र तृतीया भवति। यदि अत्र बाध्यबाधकभावः न स्यात्, अपादानम् उत्तराणि कारकानि न बाध्येरन्, तदानीं धनुषा विद्यते इत्यत्र तृतीया नासाध्येत, परन्तु सा तृतीया दृश्यते। किञ्च कर्तृकर्मादीनां षण्णामेव कारकत्वे नटस्य श्रवणं नटश्रवणम् इत्यत्र गतिकारकोपपदात् कृत् इति सूत्रेण यः स्वरः कारकमूलकः यः स्वरः भवति स अत्र न भवति। यतोहि नटस्य इत्यत्र नटस्य कारकत्वं नास्ति। किञ्च ग्रामे वासः इत्यत्र ग्रामपदस्य पूर्वपद प्रकृतिस्वरत्वं तथा दृश्यते, कारकमूलकस्वरः तत्र दृश्यते। एवं कारकं भवति क्रियाजनकं कारकं। सूत्रकारेण क्रियाजनकत्वं कारकत्वम् इति मनसि निधाय कारके इति सूत्रम् उपन्यस्तं। तदधिकारे षण्णां कारकानाम् उपन्यासः कृतः। क्रियाजनकं हि कारकं भवति। क्रियाजनकस्य क्रियायां साक्षात् अन्वयः आवश्यको भवति।
यथा ब्राह्मणस्य पुत्रं पन्थानं पृच्छति ब्राह्मणस्य अन्यथा सिद्धत्वात् कर्मसम्बन्धिनं विना कर्ममात्रेणापि पृच्छिक्रियायाः सम्भवेन कर्मसम्बन्धिनो ब्राह्मणादेः अन्यथा सिद्धत्वम्। कारकाधिकारे प्रथमं कारकं वर्तते, तत् ध्रुवमुपायपादानम् इति सूत्रेण विधीयमानं कारकम् अपादानकारकं। तर्हि अपाये विश्लेषे साध्ये विभागजनके व्यापारे तत् अनाश्रयं यद्भवति तत् अपादानं भवति। धावतोऽश्वात् पतति इत्यत्र ध्रुवत्वाय प्रकृद्धात्वर्थप्रधानीभूत व्यापारानाश्रयत्वे सति पुनः तज्जन्यविभागाश्रयत्वं ध्रुवत्वम् इति प्राचीनाः प्रायः व्याख्यान्ति। किन्तु नागेशस्तु अवधिभावोपगमाश्रयत्वे सति तदतिरिक्त अवधित्वोपयोगी व्यापारानाश्रयत्वं ध्रुवत्वम् इति लक्षणं विधाय अत्र अपादानत्वं विमृष्टं। तद्यथा उदाहरणाय अस्माभिः स्वीकर्तुं शक्यते, यथा रामो ग्रामात् आयाति, अत्र ग्रामे अपादानता नया वर्तते। तत् कर्तृसमवेता या क्रिया भवति तत्तत् क्रिया तज्जन्यः यः प्रकृतधातुः अवाच्यभूतः यः विभागः तदनाश्रयत्वम् एव अपादानत्वम् इति फलति। अत्र अस्माभिः द्रष्टुं शक्यते रामे समवेता या उत्तरदेशसंयोगानुकूला पादप्रक्षेपादिरूपागमनक्रिया तज्जन्यः प्रकृतधात्ववाच्यः यः विभागः तस्य आश्रयत्वं तदाश्रयत्वं ग्रामस्य वर्तते। अतो हेतोः ग्रामस्य अपादानता तन्मूलिका च पंचमी विभक्तिः। न हि विभागः गमधातु वाच्योऽस्ति अतः अपादानमेव अवधिभूतम्। सूत्रकारेण अपादानस्य एवं विवेचनं कृतं संक्षेपेण। वस्तुतः अत्र यः विभागः वर्तते स विभागः वास्तवपूर्वकः सम्बन्धविशेषः, अपि तु क्वचित् परिकल्पितोपि विभागः गृह्यते, बौद्धिको विभागोपि गृह्यते। तेन माथुराः पाटलीपुत्रकेभ्यः आढ्यतराः इत्यत्र पंचमी फलति। भीतरार्थानां भयहेतुः इत्यतः आरभ्य यावन्ति सूत्राणि सन्ति तानि सूत्राणि बौद्धिकम् अपादानं मत्वा सर्वं सूत्रं प्रत्याख्यातं। ध्रुवमुपायपादानम् इति सूत्रेणैव अपादानसंज्ञायां सत्यां पुनः एतेषां सूत्राणां वैयर्थ्यात् बौद्धिकपादानस्वीकारेणैव सर्वस्यापि सिद्धेः। अपादानसंज्ञायाः निरूपणानन्तरं सम्प्रदानसंज्ञायाः निरूपणं वर्तते। परन्तु अपादानविषये भर्तृहरिणा यदुक्तं तद्वर्तते अपाये यदुदासीनं चलं वा यदि वाचलं ध्रुवमेवा तदा वेशात् तदपादानमुच्यते इति कारिका। तत्रापि ध्रुवत्वं किञ्च अपादानत्वं सम्यक् विमृष्टं विद्यते। किञ्च सम्प्रदानकारकं विद्यते। एतदनन्तरं यत् सम्प्रदानकारकं 10 सूत्रैः व्यवस्थापितं विद्यते। सम्प्रदान मुख्यं सूत्रं तत्र वर्तते कर्मणा यमभिप्रैति स सम्प्रदानं। दानस्य कर्मणा यं सम्बन्धुं वाञ्छति सः सम्प्रदानसंज्ञकं भवति। सूत्रस्य सामान्यः अर्थः। परन्तु सम्प्रदानकारकं यद् विद्यते तत्र सम्प्रदानपदे वार्तिककारस्य अन्वर्थतायां तत्र आग्रहः वर्तते। सम्यक् प्रदीयते अस्मै तत् सम्प्रदानं। यत्र सम्यक् प्रदानं न सम्यक् प्रदानं नाम स्वस्वत्वनिवृत्तिपूर्वक परस्वत्वोत्पादनानुकूलव्यापारः यत् सम्प्रदानं वर्तते तादृशार्थसत्त्वे एव सम्प्रदानसंज्ञा, नो चेत् सम्प्रदानसंज्ञा न भवति। इत्येवं वार्तिककारस्य आग्रहः। परन्तु भाष्यकारस्य तावान् आग्रहः न दृश्यते। अतः अत्रैव कर्मपदस्य क्रियापरत्वेन तादृशार्थस्य उपलब्धिः भवति। यतः क्रियया यमभिप्रैति स सम्प्रदानम् इति वार्तिकं भाष्यकृता प्रत्याख्यातं। पत्ये शेते इत्यत्र पत्युः सम्प्रदानत्वाय यद् वार्तिकं कल्पितं वार्तिककृता तत् वार्तिकं प्रत्याख्यातं। पत्ये शेते इत्यत्रापि अनेनैव सूत्रेण कर्मणा यमभिप्रैति स सम्प्रदानम् इति सूत्रेणैव सम्प्रदानसंज्ञा सिद्धा भवति। एवमेव सम्प्रदानसंज्ञायाः अनन्तरं करणसंज्ञायाः कृते सूत्रत्रयम् अत्र उपादीयते। दिवः कर्म च इत्यादि। एवं साधकतमं करणम् इति प्रधानं सूत्रं। क्रियासिद्धौ प्रकृष्टोपकारकं कारकं करणसंज्ञकं भवति इति सूत्रस्य सामान्यः अर्थः। अस्यैव अर्थस्य आविष्काराय अस्यैव तात्पर्यस्य समुन्नयनाय एका कारिका प्रथते। यत् क्रियायाः
परिनिष्पत्तिर् यद्व्यापारादनन्तरं विवक्ष्यते यदा यत्र करणं तत्तदा स्मृतं। क्रियायाः परिनिष्पत्तिर् यद्व्यापारेण यद्व्यापाराभ्यवधानेन भवति तस्य करणत्वं जायते। यथा रामेण बाणेन हतो वाली, रामप्रक्षिप्तेन बाणेन वाली चर्मभेदनानुकूलव्यापारजन्यः यः प्राणवियोगरूपं फलं तस्य निष्पत्तिरभूत्। अतो हेतोः यद्व्यापाराभ्यभिहितोत्तर कालेन बाली प्राणवियोगः सञ्जातः, बाणनिष्ठव्यापारेण चर्मभेदनानुकूलव्यापारेण प्राणवियोगरूपं फलं निष्पन्नम्, अतो हेतुः बाणस्य करणत्वं जायते। अत्रैव साधकतमं करणमिति सूत्रमाश्रित्य व्याख्या कि वितता च व्याख्या टीकासु उपलभ्यते। साधनोति यत्तत् साधकं क्रियते नेनेति करणम् इति पुनः महासंज्ञा अनुरोधात् करणमित्येव आस्तां साधकमिति कथम् उपयुज्यते, तर्हि साधकपदं साधकतमार्थं भविष्यति इत्युक्त्वा साधकपदमेव साधकतमार्थं भविष्यति चेत् तर्हि तमग्रहणं व्यर्थं, तमग्रहणं व्यर्थीभूय ज्ञापयति यत् अस्मिन् कारकप्रकरणे शब्दसामर्थ्येन गम्यमानः प्रकर्षः नाश्रियते। अस्य फलं प्रदर्शितं गङ्गायां घोषः इत्यत्र। अतः दीक्षितेन उक्तं यत् तमग्रहणं किं गङ्गायां घोषः। गङ्गायां घोषः आधारोऽधिकरणमिति सूत्रेपि इयमेव दशा। आध्रियते अस्मिन्निति आधारः, अधिक्रियते अस्मिन्निति अधिकरणम्। अधिकरणम् इति महासंज्ञा एव आधारार्थस्य लाभः। पुनः अत्रापि यदि आधारपदम् आधारतमार्थं भविष्यति चेत् तर्हि तत्र सर्वावयवाधारः सर्वव्याप्त्याधारः तत्रैव अधिकरणसंज्ञा स्यात्। यत्र गौणः आधारः तत्र अधिकरणसंज्ञा न स्यात्। अतो हेतुः अत्र सर्वविधस्यापि आधारस्य अधिकरणसंज्ञा जायताम्। एतदर्थं साधकतमं करणमिति सूत्रे तमग्रहणं वर्तते। तेन अत्र तमग्रहणाभावे सर्वविधस्यापि गङ्गायां घोषः इत्यत्र गौणाधारस्यापि गङ्गायाः अधिकरणत्वात् तत्र सप्तमी दृश्यते। अत्र पुनः विशिष्टे एव साधके करणसंज्ञा अभिष्टा वर्तते। अतः अत्र तमग्रहणम् आवश्यकम् इति सर्वं मनसि आधारीकृत्य तत्र दीक्षितेन उक्तं साधकतमं करणं। तमग्रहणं किं गङ्गायां घोषः इति भूयान् विचारः विद्वद्भिः तत्र विधि क्रियते। करणसंज्ञायाः अनन्तरम् अधिकरणसंज्ञायाः विचारः वर्तते। अधिकरणम् आधारोऽधिकरणमिति पाणिनीयं सूत्रं। कर्तृकर्मनिष्ठक्रियायाः आधारः, तत्र आधारः कस्य इति जिज्ञासायां कर्तुः आधारः, किञ्च कर्तृकर्मनिष्ठक्रियायाः यः आधारः तस्य आधारस्य अधिकरणसंज्ञा क्रियते। आधारोऽपि त्रिविधः भवति, औपश्लेषिकः, वैषयिकः, अभिव्यापकश्च। औपश्लेषिकाधारस्य उदाहरणं तत्र दत्तं कटे आस्ते, किञ्च वैषयिकाधारस्य उदाहरणं तत्रैव दत्तं मोक्षे इच्छास्ति, मोक्षविषयिनी इच्छास्ति इति तत्र अर्थः। किञ्च अभिव्यापकाधारस्य उदाहरणं दत्तं सर्वस्मिन्नात्मास्ति, सर्वस्मिन्नात्मास्ति इति अभिव्यापकाधारस्य उदाहरणम्। एवं आधारोऽधिकरणमिति एकेनैव सूत्रेण अधिकरणसंज्ञाम् उक्त्वा पुनः कर्मसंज्ञायाः विधानं कृतं। वस्तुतः अधिशिंस्थासां कर्म इत्यत्रापि कर्मपदस्य उपादानं वर्तते, परन्तु तत्र यत् कर्मपदं वर्तते तत् आधारस्य कर्मसंज्ञा विधानाय वर्तते। यतोहि आधारोऽधिकरणमित्यतः आधारपदं तत्र अनुवर्तते। अतः अधितिष्ठति, अध्यास्ते वा वैकुण्ठं हरिः इत्यादीनि रूपाणि सिद्ध्यन्ति। अधिसिंस्थासां कर्म उपान्नोऽध्याङ् वसः इत्यादि रूपाणि तत्र वर्तन्ते, इत्यादि सूत्राणि तत्र उपलभ्यन्ते। अन्ते तत्रैव कर्मसंज्ञा प्रस्तावे एकं प्रमुखं सूत्रं वर्तते, कर्तुरीप्सिततमं कर्म। कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्मसंज्ञं स्यात् इति सूत्रस्य सामान्योऽर्थः। तत्र कर्तुः क्रियया आप्तुम् अभिलष्यमानं यत् इष्टं भवति, अभिलष्यमानम् इष्टं यद् भवति तत् कर्मसंज्ञकं भवति। यथा कर्तृवृत्तिव्यापारजन्यफलस्य यः आश्रयो भवति तस्य कर्मसंज्ञा भवति। वस्तुतः तथाविधं कर्म बहुविधं भवति। प्राप्यं कर्म, विकार्यं कर्म, किञ्च निर्वर्त्यं कर्म भवति। यथा अहं विद्यापीठं गच्छामि, अत्र प्राप्यं कर्म वर्तते, किञ्च काष्ठं भस्म करोति इत्यत्र विकार्यं कर्म वर्तते, किञ्च घटं निर्माति, घटं करोति इत्यत्र निर्वर्त्यं कर्म वर्तते, घटः इति। एवं बहुविधं कर्म वर्तते, बहुविधं कर्म भवति, तत्र तस्य व्याख्यानं दृश्यते। वस्तुतः अष्टाभिः सूत्रैः कर्मसंज्ञायाः निरूपणं सूत्रकारेण कृतम्। अन्ते
कर्तृसंज्ञायाः निरूपणं कृतं। तदर्थं सूत्रं विद्यते स्वतन्त्रकर्ता इति प्रथमं सूत्रं। तस्य अर्थः इत्थं क्रियते, क्रियायां स्वातन्त्र्येण विवक्षितोऽर्थः कर्ता स्यात्। स्वातन्त्र्यं नाम प्रकृतिधातुपात्तव्यापाराश्रयत्वं, तदेव स्वातन्त्र्यं। परन्तु विवक्षते इति तत्र उच्चार्यते। क्वचित् यथा रामः गृहं गच्छति तर्हि उत्तरदेशसंयोगानुकूलव्यापारस्य आश्रयः रामः, अतः रामस्य कर्तृत्वं व्यापाराश्रयत्वात्। किञ्च एवं भूतोऽपि कर्ता बहुविधः भवति। प्रोज्यकर्ता भवति, प्रोजककर्ता च भवति। प्रोज्यकर्ता प्रोजककर्ता च उभयविधः कर्ता दृश्यते। त्रिविधोऽपि कर्ता, किञ्च कर्मकर्ता इत्यपि कश्चित् कर्ता भवति। अत्र अस्माभिः इत्थं विवक्षते यदा यत्र किञ्च क्रियायां स्वातन्त्र्येण विवक्षितोऽर्थः कर्ता स्यात् यद् उच्चार्यते, तर्हि विवक्षते इति कथम् उपादीयते? यदा करणस्यापि कर्तृत्वेन विवक्षा क्रियते, व्यापाराश्रयत्वेन विवक्षा क्रियते चेत् तदानीं तस्यापि कर्तृत्वं जायते। यथा रामः अशिना वृक्षं छिनत्ति, तदानीं यदि कर्तृगतव्यापारस्य यदि गोपनम् अभीष्टं स च व्यापारः विवक्षितः न भवेत्। किञ्च करणस्यापि तैक्ष्ण्यात् तद्गतव्यापारस्यैव उन्नेयता यदि अभीष्टा चेत् तदानीं करणस्यापि कर्तृत्वेन विवक्षा भवति, यथा अशिच्छिनत्ति। तर्हि अत्र करणीभूतस्य असेः व्यापाराश्रयत्वात्, छेदनव्यापाराश्रयत्वात् अत्र कर्तृत्वं जायते। किञ्च आधारस्यापि क्वचित् विवक्षया कर्तृत्वं भवति। तद् यथा स्थाली पचति, स्थाल्यां पचति इति वक्तव्ये स्थाली वस्तुतः आधारः विक्लित्तनुकूलव्यापारस्य। अथापि यदि तत्र यदि कर्तृत्वं व्यापाराश्रयत्वम् अभीष्टं भवति तदानीं स्थाली पचति इत्यपि भवत्येव। एवम् अस्माभिः संक्षेपेण विचारः कृतः यत् प्रथमाध्यायस्य तृतीये पादे चतुर्थे पादे च यावन्ति प्रकरणानि सन्ति, यानि सूत्राणि पठितानि, यथाक्रमं सङ्गत्या यथाक्रमं निवेशितानि यानि सूत्राणि, तेषां समेषां सूत्राणां क्रमशः यथासम्भवं निरूपणं मया विधायि अत्र संक्षेपः क्रियते। पूर्वं अत्र आगतानां संज्ञासूत्राणां विवेचनं कृतं। तत्र धातुसंज्ञा भवतु, नदीसंज्ञा, घीसंज्ञा, पदसंज्ञा, भसंज्ञा, संज्ञानां निरूपणं कृतं। किञ्च याः काचन परिभाषाः अभूवन्, किञ्च अधिकारसूत्रं वर्तते तस्यापि निरूपणं कृतं। किञ्च आत्मनेपदविधानाय परस्मैपदविधानाय यावन्ति सूत्राणि सूत्रकारेण उपन्यस्तानि तेषां समेषां सूत्राणाम् अत्र संक्षेपेण यथासम्भवं निरूपणं कृतम्। अन्ते च कारकाधिकारे कारकलक्षणमुपादाय क्रियाजनकं कारकं भवति इति लक्षणमुपादाय यावन्ति कारकानि सन्ति, षट्कारकानि सन्ति, षण्णामपि कारकानां यथाक्रमं सूत्रकारेण विन्यासः कृतः। तेषां समेषां यथा मनीषम् अत्र मया उपपादनं कृतम्। ओम्।